सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृति आदारं सर्वविद्यानामयग्रीवमुपास्महे स्वतःसिद्धं शुद्धस्फटिकमणिभूप्रतिभटं सुधासदृचिभिर्युतिभिरवधात त्रिभुवनम् अनन्तैश्व अताशेषावत्यम हयवदन मीरी महिमहा समाहार सामना प्रतिबद्धमर्चा धामयदुषाम लयो प्रक्षुहाना लहरी विदतेर धोदा दलदे कता दर्पक्ष भेद कता कुलकोला हलभवम हरत्वंतत्वांतम हयवदन हेशा हला

अद्यापि ते भूतिमदृष्टपारां स्नुवन्ना त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्यारोतन धर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन्नियतम् विरिञ्च माजाम् निथे वञ्चित भावथेयः दैत्यापणीतां दययैव भूयोपि अध्यापयस्याणि हमान् चेत्वं नितर पडोलाम यवदूय सत्वै बृहस्पतिम वत्त्यसेय तस्वं तेणैव अग्नौ समिद्धार्जिति

भाजह किं करवते तस्य किरो यथारहम अपेक्षानार्थम कलयन्ति येत्वां आप्लावयन्तं विशदाइमयउ खैहि पाच्छाम प्रवाहैर निवारितैस्ते गुरुभ्यो नमः